शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योती नमोऽस्तु ते दिव्या दिव्या रे दीपत्कार कानि दिव्याला दिव्यालापाहुन नमस्कार तिळाचे तेल कापसाची वात दिवा ते देवा पाशी उजेड पडे विष्णू पाशी माझा नमस्कार सर्व देव देवतान पाशी ये लक्ष्मी बैस बाजे माझ घर तुला साजे घरातली इडा पिडा बाहेर जाऊ दे बाहेरची लक्ष्मी घरात येऊ दे घरच्या सर्वाना उदंड आयुष्य सुख समाधान शांती लाभू दे गणाधीशजो ईश सर्वा गुणांसा मूारम्भ आरम्भतो निर्गुणा नमो शारदा मूळचत्वार वाचा गमुपन्थ आनन्तयाराघवाचा मना सज्जना श्री चिवे पाविजे तो स्वभावे जनी निंदते सर्व द्यावे जनी जनि सर्व सर्वभावे करावे प्रभाते मनी रामचिन्तितजावा पुे खरी राम, राम आधिवदावा सदाचारहा थोर सडु नयतो जनो चितो मानवि धन्यो मनावासना दुष्टकामानये रे मना सर्वथा पापबुद्धि न को रे मना धर्मता नीति सोडु न कोः मना अन्तरि सारविचार राहो मना पापसङ्कल्प सोडु द्यावा मना सत्य संकल्प जीवि धरावा मना कल्पना ते नको विषया विकारे हो जनी सर्वी क्रोधः खेदकारी न को रे मना कामनानाविकारी न कुरे रे मना लोभः अङ्गीकारना मत्सरुदम्भारु मना, मत्सरु मना श्रेष्ठ धारिष्टजीवि धरावे मना बोलने जावे, स्वये सर्वदा नम्रवाचे वदावे मना सर्वलोकान् ववावे, नी वावे कीर्ति मागे उरावी, मना सज्जना हेची क्रिया धरावी, मना चन्दना परित्वा झिजावे, परि अन्तरि ववावे भवावे नकोरे मना द्रव्यते स्वार्थ बुद्धि नरे पापसांसे घडे भोगणे पापते न नहोता मना सारिखे दुख मुठे सदा सर्वदा प्रीतिरामी धरावि दुखाची स्वये साण्डिजीवी करावी देहे दुःखते सुखमानीत जावे विवेके सदा सस्वरूपी भरावे मारुति श्री श्रीगणेशाय न महा भीमरूपी महारुद्रा वज्रहनुमान मारुति वनारी सूता रामदूता प्रभञ्जना महाबळी प्राणदाता सकला उठवी बळे सौख्यकारी दुःखहारी दूतवैष्णवगायका दीनाथा हरिरूपा सुन्दरा जगदान्तरा पातालदेवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे उचली बाहो आवेशे लोटला पुढे काळाग्निकाळरुद्राग्नि देखता कापति भये ब्रह्माण्डे मायली नेणो आवळे दन्तपङ्गति नेत्राग्नी चालिल्या ज्वाला भ्रुकुटी ताठिल्या बळे पुच्छते मुरडिले माथा किरीटी कुंडले बरी सुवर्णकटिका सोटी किंकिणी नागरा ठकारे पर्वता ऐसा नेटका सडपातडु पाहता मोठे महाविद्युल्लते परी। कोटीच्या कोटी, कोटी उड्डाणे झेपावे उत्तरेकडे कडे सारिखा द्रोणू क्रोधे उत्पाटीला बळे आणिला मागुतीनेला आला गेला मनोगती मनासी टाकिले मागे गतीसी तुळणा नसे अणुपासो ब्रह्मांडाये वढा होत जातसे। तयासी सी तुलना कोे मेरुमन्दार धाकुटे ब्रह्माण्डा भोवते वेढे वज्रपुच्छु करुषके तयासी तुळणा कैची ब्रह्मांडी पाहता नसे आरक्त देखिले डोळा ग्रासिले सूर्यमण्डला वाढता वाढता वाढे भेदिले शून्यमण्डला धनधान्य धनधान्यपशुवृद्धिपुत्रपौत्रसमस्तैः पावतीरूपविद्यादिस्तोत्रपाठे करुनिया भूतप्रेतसम्बन्धादिरोगव्याधिसमस्तैः नासति तुटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा शोभली शो बरी दृढदेहो निसन्देहो गुणे रामदासी अग्रगण्यो कपिकुलासिमण्डनू रामरूपी अन्तरात्मा दर्शने दोषना सती श्री श्रीरामदासकृत्सङ्कटनिरसनं श्रीमारुतीस्तोत्रं सम्पूर्णम् श्रीगणपतिस्तोत्र प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद् गणपतिस्तोत्रं षड्भिर्मासफलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तत् विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनिरसननाम गणेशस्तोत्रं सम्पूर्णं गणपति स्तोत्र प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यं मायुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं षड्भिर्मासं षड्भिर्मासफलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यात्समर्पयेत् तत् विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे गणेशस्तोत्रं सम्पूर्णम्